श्रीगणेशाय नमः श्रीगुरुभ्यो नमः श्रीषण्मुखतण्डकं श्रीपार्वतीपुत्र मां पाहि वल्लीष त्वत्पादपङ्केजसेवारतोऽहं त्वदीयां नुतिं देवभाषागतां कर्तुमारब्धवानस्मि सङ्कल्पसिद्धिं कृतार्थं कुरु त्वं भजे त्वां सदानन्दरूपं महानन्ददातारमाद्यं परेशं कल्लत्रोल्लसत् पार्श्वयुग्मं वरेण्यं विरूपाक्षपुत्रं सुराराध्यमीशं रवीन्द्रग्निनेत्रं द्विषड्बाहुसंशोभितं नारदागस्य कण्वात्रिजाबालिवाल्मीकिव्यासादिसङ्कीर्तितं देवराट्पृत्रिकि त्रिकालिङ्गिताङ्गं वियद्वाहिनीनन्दनं विष्णुरूपं महोग्रम् उदग्रं सुतीक्षं महादेववक्त्राब्जभानुं पदाम्भोजसेवासमायात् भक्तालिसंरक्षणायत्तचित्तम् उमाशर्वगङ्गाग्निषट्कृत्तिकाविष्णु ब्रह्मेन्द्र दिक्पालसम्पू संलब्धरूपं मयूराधिरूढं भवाम्भोधिपोतं गुहं वारिजाक्षं गुरुं सर्वरूपं नतानां शरण्यं बुधानां वरेण्यं सुविज्ञानवेद्यं परं पारहीनं पराशक्तिपुत्रं जगज्जालनिर्माणसम्पालनाहार्यकारं सुराणां वरं सुस्थिरं सुन्दराङ्गं स्वभक्तान्तरङ्गाब्जसञ्चारशीलं सुसौन्दर्यगाम्भीर्य सुस्थैर्ययुक्तं द्विषड्बाहुसङ्ख्यायुधश्रेणिरम्यं महान्तं महापापदावाग्निमेघम् अमोघं प्रसन्नम् अचिन्त्यप्रभावं सुपूजासुतृप्तं नमल्लोककल्पम् अखण्डस्वरूपं सुतेजोमयं दिव्यदेहं भवद्वां तनाशाय सूर्यं धरोन्मीलितां भोजनेत्रं सुरानीकसम्पूजितं लोकशस्तम् सुहुस्सहुस्ताद्धृतानीकशस्त्रं निरालम्बमाभासमात्रं शिखामध्यवासं परं धाममाद्यन्तहीनं समस्ताघहारं सदानन्ददं सर्वसम्पत्प्रदं सर्वरोगापहं भक्तकार्यार्थसम्पादकं शक्तिहस्तं सुतारुण्यलावण्यकारुण्यरूपं सहस्रार्कसङ्काशसौवार्ण सौवर्णहारालिसंशोभितं हा, षण्मुखं कुण्डलानां विराजत्सुकान्त्यं चित्तेर्गण्डभागै सुसंशोभितं भक्तपालं भवानीसुतं देवमीशं। कृपावारिकल्लोलभास्वत्कटाक्षं भजे शर्वपुत्रं भजे कार्तिकेयं भजे पार्वतीयं भजे पापनाशं भजे बाहुलेयं भजे साधुपालं भजे सर्परूपं भजे भक्तिलभ्यं भजे रत्नभूषं भजे तारकारिं धरस्मेरवक्त्रं सिखिस्तं सुरूपं कटिन्यस्तहस्तं कुमारं भजे हं महादेव संसारपङ्काब्धिसम्मग्नमज्ञानिनं पापभूयिष्ठ ष्टमार्गेचरं पापशीलं पवित्रं कुरुत्वं प्रभो त्वत्कृपावीक्षणैर्मां प्रसीदप्रसीदप्रपन्नार्तिहाराय संसिद्ध मां पाहि वल्लीश श्रीदेव सेनेश तुभ्यं नमो देव देवेश सर्वेश सर्वात्मकं सर्वरूपं परं त्वां भजेहं भजेहं भजेऽहम् इति श्रीषण्मुखदण्डकम् నా ఈ ప్రయత్నం మీకు నచ్చినట్లయితే భక్తి అన్లిమిటెడ్ ఛానల్ని సబ్స్క్రైబ్ చేసుకుని మీ అభిప్రాయాలను కామెంట్స్ రూపంలో తెలియజేయండి